श्री गणेशाय नमः। सुं शुक्राय नमः। शुक्रकवचम्। ॐ अस्य श्री शुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्री शुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः, पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः, वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्, भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः, नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः, जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः, गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः, सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्री शुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्री शुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः, नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः, पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः, वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्, भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः, नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः, कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः, जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः, गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः, सर्वाण्यङ्गानि मे पातु स्वर्णमालापरिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः, न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्री शुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्री शुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः श्रीशुक्रो देवता शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान् भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः य इदं कवचं दिव्यं पठति श्रद्धयान्वितः न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः अनुष्टुप् छन्दः श्रीशुक्रो देवता शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्रीशुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्रीशुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत् कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु। पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्रीशुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्रीशुक्रो देवता, शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः। ॐ अस्य श्रीशुक्रकवचस्तोत्रमन्त्रस्य भारद्वाज ऋषिः, अनुष्टुप् छन्दः, श्रीशुक्रो देवता। शुक्रप्रीत्यर्थे पाठे विनियोगः। मृणालकुन्देन्दुपयोजशुभ्रं पीताम्बरं प्रसृतमक्षमालिनं समस्तशास्त्रार्थविधिं महान्तं ध्यायेत्कविं वाञ्छितमर्थसिद्धये। ॐ शिरो मे भार्गवः पातु भालं पातु ग्रहाधिपः। नेत्रे दैत्यगुरुः पातु श्रोत्रे च चन्दनद्युतिः। पातु मे नासिकां काव्यो वदनं दैत्यवन्दितः। वचनं चोसना पातु कण्ठं श्रीकण्ठभक्तिमान्। भुजौ तेजोनिधि पातु कुक्षिं पातु मनोव्रजः। नाभिं भृगुसुतः पातु मध्यं पातु महीप्रियः। कटिं मे पातु विश्वात्मा उरु मे सुरपूजितः। जानुं जाड्यहरः पातु जङ्घे ज्ञानवताम्बरः। गुल्फौ गुणनिधिः पातु पातु पादौ वराम्बरः। सर्वाण्यङ्गानि मे पातु स्वर्णमाला परिष्कृतः। य इदं कवचं दिव्यं पठति श्रद्धयान्वितः। न तस्य जायते पीडा भार्गवस्य प्रसादतः।